ॐ पादपादहस्तु मे अक्षाः इमानि पुष्पाणि न विद्यो न वेदयामि। ॐ गोवेभ्यो नमः। गन्ध्वारं दुरादृशानतपुष्टाङ्ग्रीश्वरीश्वर्यं सर्वभूतानां दुरादृशानतपुष्टाङ्ग्रीश्वरीश्वर्यं सर्वभूतानां तां सप्तश्रियम्। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणी नमस्ते। ॐ ब्रह्मा जगना ब्रह्मा प्रसाद शिवता सुर्चो वेनावासा उदयोपमासिष्टा तमस्योनिमस्तशिवा ब्रह्मणे नमः। ਸਾਰੇ ਤੋਂ ਉਸੀ ਦਿਓ। जना ब्रह्मा प्रसाद शिवता सुर्चो वेनावा सा उदयोपमासिष्टा तस्योनिमस्तशिवाः। ਇਸ ਭਾਰੀ ਕਰਾਇਓ। युवा सुवासा पृथिवीत स्वासे अक्षतं पुष्पं समर्पयामि। ॐ कूर्मे नमः, सर्वेभ्यो देवेभ्यो नमः, वास्तोष्पतये नमः, नवकुलाय विद्महे विषदन्ताय धीमहि तन्नो सर्पा प्रचोदयात्। अच्छा। ਲੈ ਜਾ। अच्छा, पीछे हो थोड़ा सा। सच्चा प्यारा रखो ना ये साइड ध्यान दो जरा, सच्चा। ओम मंगलम भगवान मंगलम गरुड़या मंगलम पुंडरीकाक्षाय। ਸੱਜਾ ਸੱਜਾ ਬੈਠ। ओम शुक्लांबरधरं देवं शशिवर्णं। ਚਲ ਜੋਤੀ। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न स्वस्ति न पूषा विश्ववेदाः स्वस्ति न तारको वरिष्ठमेः स्वस्ति न। इधर। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः ਲਈ ਆਪਾਂ। स्वस्ति न पूषा विश्ववेदाः स्वस्ति न सारेः स्वस्ति नो बृहस्पतिः ददातु पृथिव्यां पयोखदेशो पयोदव्यन्तरिक्षे पयोद्याः वयस्वती प्रदिशः सन्तु वयं विष्णुराटमसि विष्णो शन्वैतस्तौ विष्णो सूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णुदेवता देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतिन्द्रो देवता वरुणो देवता विश्वानि देव सवितुदुरितानि रामहे पदे शमसदि पदे चतुष्पदे विश्वं पुष्टं रामे एतं ते देव बृहस्पताय ब्रह्मणे तेन जग्मवतेन जग्मति तेन बोलो यज्ञ नारायण भगवान की जय, नारायण भगवान की जय। गंगा सिंधु सरस्वती यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रदया चरमरवती वेदिका विप्रा वेत्रवती महासुर नदी ख्याता जजा गंडकी पूर्णा पूर्ण जले समुद्र सहिता। मंगलम मंगलम भगवान विष्णु मंगलम गरुड़ध्वजा मंगलम पुंडरीकाक्षाय मंगलाय तनो हरि। मथा टेक लो। ਭਾਈਆ ਦਾ ਪਹਿਲਾਂ ਫਿਰ। शुभ स्वागतम महाराज, शरणागतम महाराज, स्वागतम महाराज, शुभ स्वागतम महाराज। गुरुर्ब्रह्मा गुरुर्विष्णू गुरुर्देवो महेश्वरा, गुरुर्साक्षात् ब्रह्मा तस्मै श्री गुरुवे।